हरि ओं नमस्कारः शुभसन्ध्या मित्राणि अहमस्मि गणेशः PSS क्यूचर यूट्यूब चैनल पक्षतः भवतां भवतीनां च सर्वेषां हार्दं स्वागतं करोमि। मित्राणि ये संस्कृतेन केन्द्रीय संस्कृत विश्वविद्यालये शिक्षाशास्त्री BEd शिक्षाचार्य MEd आचार्य कर्तुम् इच्छन्ति तेषां प्रति एषा सूचना केन्द्रीय संस्कृत विश्वविद्यालय पक्षतः। तर्हि आवेदन यदा भविष्यति शिक्षा आचार्य शिक्षाशास्त्री आचार्य कृते कड् किं किम् अस्ति तद्विषये अद्य वयं जानीमः। तर्हि आगच्छन्तु विलम्बं न कृत्वा वयं सब्जेक्ट कार्ड क्वेश्चन कार्ड पश्यामः। मित्राणि यदि भवन्तः इच्छन्ति शिक्षाशास्त्री BEd कर्तुं तर्हि आवेदनं करिष्यन्ति एव। पश्यन्तु कार्ड् अस्ति BEd कृते शिक्षाशास्त्री कृते ACQP01 शिक्षाशास्त्री आवेदनाय अस्तु। BEd कृते तथैव शिक्षाचार्य MEd कृते MED ACQP02 शिक्षा आचार्य MEd कृते अस्तु। तथैव पश्यन्तु आचार्य इन साहित्य ये एव साहित्ये PG कर्तुम् इच्छन्ति आचार्य कर्तुम् इच्छन्ति तेषां प्रति कोड् भविष्यति तेषां कृते कोड् भविष्यति ACQP19। पश्यन्तु मित्राणि सावधानतया पश्यन्तु नोट् कुर्वन्तु। प्रस्पेक्टर् पठित्वा एव सम्यक्तया पठन्तु अनन्तरम् आवेदनं कुर्वन्तु। समयः अस्ति समयविषये अपि आवेदनं कृते कियत् कालमे ते एव निर्धारित वयं पश्यामः। तथैव पश्यन्तु ये इच्छन्ति आचार्य इन दर्शन सांख्य योग न्याय मीमांसा वैदिक वेदांत काश्मीरीय शैव दर्शन जैन दर्शन बौद्ध दर्शन एतेव आवेदन करिष्यन्ति। क्वेश्चन कोड पश्यन्तु ACQP24। ये इच्छन्ति धर्मशास्त्रे आचार्य कर्तुं तेषां कृते कोड अस्ति ACQP05। तथैव मित्राणि आचार्य इन प्रकृति कृते LAQP31। अनन्तरम् आचार्य MA इन पाली LAQP28। अनन्तरम् ACQP22 आचार्य इन पौरोहित कर्मकांड। तर्हि आचार्य इन वेद पौरोहित कर्मकांड ACQP22। तथैव पश्यन्तु कोड अस्ति आचार्य इन व्याकरण। आचार्य इन व्याकरण एव आवेदनं कर्तुम् इच्छन्ति ACQP26। अनन्तरम् आचार्य इन पुराण इतिहास ACQP16। अनन्तरम् आचार्य इन ज्योतिष ACQP15। तर्हि पुराण इतिहास कृते ACQP16 आचार्य इन ज्योतिष कृते ACQP15। तर्हि पश्यन्तु अहं डिस्क्रिप्शन् मध्ये अपि लिङ्क् दास्यामि। तर्हि आवेदनं भविष्यति कथं भविष्यति आवेदनं तु प्रचलति इदानीं। डेड्लैन् पश्यन्तु डिसेम्बर् मासस्य 26 दिनाङ्कतः आरभ्य आवेदन प्रक्रिया प्रचलति। अन्तिमदिनाङ्क आवेदनस्य 25 जान्वारी
चतुर्विंशति अधिकः द्विसहस्र। तर्हि आवेदन भवन्तः एव NTA वेब्सैट् मध्ये गच्छन्तु। तत्र प्रस्पेक्टर् सम्यक्तया पठन्तु, आवेदनं कुर्वन्तु। यदि समस्या भवति चेत् सहसा एव कमेण्ट् कुर्वन्तु। अहं यथामति यथाशक्ति एव सहयोगं करिष्यामि। अस्तु मित्राणि, जयतु संस्कृतं, जयतु भारतं, वन्दे संस्कृतमातरं, जय जगन्नाथ।